याति धनदो याति निधनम्। जितन्द्रे नागेन्द्रे समृद्धिं तृणयतो महासंवर्ताग्निर्विरचयति नीराजनविधिं स्वाहा। ॐ चतुष्षष्ट्या तन्द्रैः सकलमतिसन्धाय भुवनम् स्थितस्तत्तत्सिद्धिप्रसवपरतन्त्रैः पशुपतिः पुनस्त्वन्निर्बन्धादखिल पुरुषार्थैकघटना स्वतन्त्रं द्रेतन्त्रं क्षितितलमपातिरतिदम् स्वाहा। ॐ शिवः शक्तिः कामः क्षितिरतरभिश्चेतकिरणः स्मरोऽहं सशग्रस्तदनु च परामारहरयः अमे हृल्लेकाभिस्तिसृभिरवसानेषु घटिताः भजन्ते वर्णास्ते तव जननि नामावयवताम् स्वाहा। ॐ स्मरं योनिं लक्ष्मीं हृदयमिदमादौ तव मनोः निधायैके नित्ये निरवधि महाभोगरसिकाः भजन्ति त्वां चिन्तामणिगुणनिबद्धाक्षबलयाः शिवाग्नौ जुह्वन्तः सुरभिघृतधारा कुतिशतैः स्वाहा। तदितरजने कुत्सनपरा सरोषा गङ्गायां गिरिशचरिते विस्मयवती हराहिभ्यो भीता सरसिरुह सौभाग्यजननी सखेषु स्मेराते मयि जननि दृष्टिः सकरुणा स्वाहा। ॐ गते कर्णाभ्यर्णं गरुत इव पक्ष्माणि दधति पुरां भेतुश्चित्तप्रशमरसविद्रावणफले इमे नेत्रे गोत्रा धरपतिकुलोत्तं सकलिके तवाकर्णाकृष्टस्मरशरविलासं कलयत स्वाहा। ॐ विभक्तत्रैवर्ण्यव्यतिकलितलीलाञ्जनतया विभाति त्वन्नेत्रत्रितयमिदमीशानदयिते पुनः स्रष्टुं देवान् द्रुहिण हरिरुद्रानुपरतान् रजः सत्त्वं बिभ्रत्तमहि गुणानां त्रयमिव स्वाहा। ॐ पवित्रीकर्तुन्नः पशुपतिपराधीनहृदये दयामित्रैर्नेत्रैररुणधवलश्यामरुचिभिः न दशोणो गङ्गा तपनतनयेति ध्रुवमयम् त्रयाणां तीर्थानामुपनमयसि सम्भेदमनघम् स्वाहा। ॐ निमेषोन्मेषाभ्यां प्रलयमुदयं याति जगति तवेत्याहुः सन्तो धरणिधरराजन्यतनये त्वदुन्मेषाज्जातं जगदिदमशेषं प्रलयतः परित्रातुं शङ्के परिहृतनिमेषास्तव दृशः स्वाहा। ॐ तवापर्णे कर्णे जपनयनपैशून्यचकिता निलीयन्ते तोये नियतमनिमेषाः शपरिकाः इयं च श्रीर्बद्धच्छदपुटकवाटं कुललयम् जघाति प्रत्यूषे निशि च विघटय्य प्रविशति स्वाहा। ॐ दृशाद्राघीयस्य दरदलितनीलोत्पलरुचा दवीयां सन्दीनं स्तपय कृपया मामपि शिवे। अनेनायं धन्यो भवति न च ते हानिर्यता। वने वा हर्म्ये वा समकरनिपातो हिमकरः स्वाहा। ॐ अरालन्ते पाली युगलमगराजन्यतनये न केशामाधत्ते कुसुमशरकोदण्डकुतुकम् तिरश्चीनो यत्र श्रवणपथमुल्लङ्घ्य विलसत् न पाङ्गव्यासङ्गो दिशसि शरसन्धानदिशणाम् स्वाहा। ॐ स्फुरद्गण्डाभोगप्रतिफलिनताटङ्कयुगलम् चतुश्चक्रम् मन्ये तव मुखमिदम् मन्मथरथम् यमारुह्यद्रुह्यत्यवनिरतमर्केन्दुचरणम् महावीरो मारः प्रमथपतये सज्जितवते स्वाहा। ॐ सरस्वत्या सूक्तिरमृतलहरी कौशलहरीः पिबन्त्याः शर्वाणि श्रवणचुलुकाभ्यामविरलम् चमत्कारश्लाघा चलितशिरसः कुण्डलगणो झनत्कारैस्तारैः प्रतिवचनमाचष्ट इव ते स्वाहा। ॐ असौ नासावंशस्तु हिनगिरिवंशध्वजपटी त्वदीयो नेदीयः फलतु फलमस्माकमुचितम् वहत्यन्तर्मुक्ताः शिशिकरनिःश्वासगलितम् समृद्ध्या यत्तासां बहिरपि च मुक्ता मणिधरः स्वाहा। ॐ प्रकृत्या रक्तायास्तव सुदतिदन्तच्छदरुचेः प्रवक्ष्ये सादृश्यं जनयतु फलं विद्रुमलता न बिम्बं तद्बिम्ब प्रतिफलनरागादरुणितम् तुलामध्यारोढुं कथमिव विलज्जेत कलया स्वाहा। ॐ स्मितज्योत्स्नाजालं तव वदनचन्द्रस्य पिबताम् चकोराणामासीदतिरसतया चञ्चुजडिमा अतस्ते शीतांशो रमृतहरीमां लरुचयः पिबन्ति स्वच्छन्दं निशि निशि वृषङ्काञ्चिकतिया स्वाहा। ॐ अविश्रान्तं पत्युर्गुणगणकथाम्रेण न जपा जपा पुष्पच्छाया तव जननि जिह्वा जयति सा यदग्रासीनायाः स्फटिकदृशदच्छच्छविमयी सरस्वत्या मूर्तिः परिणमति माणिक्यवपुषा स्वाहा। ॐ रणे जित्वा दैत्यानपहृतशिरस्त्रैः कवचिभिः निवृत्तैश्चण्डांश त्रिपुरहर निर्माल्य विमुखैः विशाखेन्द्रोपेन्द्रैः शशिविशदकर्पूरशकला विलीयन्ते मातस्तव वदनकाम्बूलकबला स्वाहा। ॐ विपञ्चा गायन्ति विविधमपदानं पशुपतेः त्वयारब्धे वक्तुं शलितशिरसा साधुवचने त्वदीयैर्माधुर्यैरपलपिततन्त्रीकलरवाम् निजां वीणां वाणी निचुलयति चोलेन निवृतं स्वाहा। ॐ कराग्रेण स्पृष्टं तुहिनगिरिणा वत्सलतया गिरीशेनोदस्तं मुहुरधरपानाकुलतया करग्राह्यं चम्भार्मुखमुखरप्रन्तं गिरिसुते कथङ्कारं भ्रोमस्तव जुबुकमौपम्यरहितं स्वाहा। ॐ भुजाश्लेषान्नित्यं पुरदमयितुः कण्टकवती तव ग्रीवा धत्ते मुखकमलनालश्रियमियम् स्वतः श्वेता काला गरुबहुलजम्बालमलिना मृणालीलालित्यम् वहति यदधो हारलतिका स्वाहा। ॐ गले रेखास्तिस्रो गतिगमकगीतैकनिपुणे विवाहव्यानद्ध प्रगुणगुणसङ्ख्या प्रतिभुवः विराजन्ते नानाविधमधुररागाकरभुवा त्रयाणां ग्रामाणां स्थितिनियमसीमान इव ते स्वाहा। सारस्वतमिव दयावत्या दत्तं द्रविणशिशुरास्वाद्यत भजत् कवीनां प्रौढानामजनिकमनीयः कवयिता स्वाहा। ॐ हरक्रोधाज्वाला बलिभिरबलीढेन वपुषे गभीरे तेनाभि सरसि कृतसङ्गो मनसि जः समुत्तस्थौ तस्मादचलतनये धूमलतिका जनस्ताञ्जानीते तव जननि रोमा बलिरिति स्वाहा। ॐ यदेतत्कालिन्दी तनुतरतरङ्गाकृति शिवे कृशे मध्ये किञ्चिज्जननि तव यद्भाति सुधियाम् विमर्दादन्योन्यम् कुचकलशयोरङ्गदगदम् तनोभूतं व्योम प्रविशति वनाभिं कुहरिणीं स्वाहा। ॐ स्थिरो गङ्गावर्तस्तनकमलरोमाबलिलता कलावालङ्कुण्डं कुसुमशरतेजो हतभुजः रतेर्लीलागारं किमपितवनाभिर्गिरिसुते बिलद्वारं सिद्धेर्गिरिशनयनानां विजयते स्वाहा। ॐ संसारभ्रमणपरितापोपशमनम् वसन्ति मच्चेतो ह्रदभुवि शिवानन्दलहरि स्वाहा। ॐ त्रयी वेद्यं हृद्यं त्रिपुरहरिमाद्यं त्रिनयनं जटाभारोधारं चलदुरगहारं मृगधरं महादेवं देवं मयि सदय भावं पशुपतिं चिदालम्बं साम्भं शिवमतिविडम्बं हृदि भजे स्वाहा। ॐ सहस्रं वर्तन्ते जगति विबुधाः क्षुद्रफलदा न मन्ये स्वप्ने वा तदनुसरणं तत्कृतफलम् हरिब्रह्मादीनाम् अपि निकटभाजामसुलभम् चिरं याचे शम्भो शिवतिवपदाम्भोजभजनं स्वाहा। ॐ स्मृतौ शास्त्रे वैद्ये शकुनकपितानानफणितौ पुराणे मन्त्रे वा स्तुतिनटनहास्ये श्रचतुरः कथं राज्ञां प्रीतिः भवति मयि कोऽहं पशुपते पशुं मां सर्वज्ञ प्रथितकृपया पालय विभो स्वाहा। ॐ घटो वा मृत्पिण्डोऽप्यणुरपि च धूमोऽग्निरचलः पटो वा तन्तुर्वा परिहरति किं घोरशमनम् वृथा कण्ठक्षोभम् वहसि तरसा तर्कवचसा पदाम्भोजं शम्भोः भज परमसौख्यं व्रजसुधे स्वाहा। ॐ मनस्ते पादाब्जे निवसुवचस्तोत्रपणितौ करौ चाभ्यर्चायां श्रुतिरपि कथा कर्णननिधौ तव ध्याने बुद्धिः नयनयुगलं मूर्तिविभवे परग्रन्थान् कैर्वा परमशिव जाने परमतः स्वाहा। ॐ यथा बुद्धिः शुक्तौ रजतमिति काचाश्मणिमणिः जले पैष्टे क्षीरं भवति मृगतृष्णासु सलिलम् तथा देवभ्रान्त्या भवति भवदन्यं जनजनो महादेवेशं त्वां मनसि च नमत्वा पशुपते स्वाहा। गभीरे कासारे विशति विजने घोरनिवने विशाले शैले च भ्रमति कुसुमार्थम् जडमतिः। समर्प्यैकम् चेतः सरसिजमुमानाथ भवते सुखेनावस्थातुम् जन इह जानाति किमहो स्वाहा। ॐ नरत्वम् देवत्वम् नगवनमृगत्वम् मशकता पशुत्वम् कीटत्वम् भवतु विहगत्वादिजननम् सदा त्वत्पादाब्जस्मरण परमानन्दलहरी विहारासक्तम् चेद्धृदयमिह किन्तेन वपुषा स्वाहा। ॐ वटुर्वागेही वा यतिरपि जटी वा तदितरो नरो वा यः कश्चित् भवतु भव किन्तेन भवति। यदीयम् हृत्पद्मम् यदि भवदधीनम् पशुपते तदीयस्त्वम् शम्भो भवसि भवभारम् वसि स्वाहा। ॐ गुहायाम् गेहे वा बहिरपि वने वा त्रिशिखरे जले वा वह्नौ वा वसतु वसते किं वद फलम् सदा यस्मै वान्तः करणमपि शम्भो तव पदे स्थितं चेद्योगोऽसौ स च परमयोगी स च सुखी स्वाहा। ॐ असारे संसारे निज भजन दूरे जडधिया भ्रमन्तं मामन्धं परमकृपया पातुमुचितम् मदन्यः कोधीनः तव कृपण रक्षाति निपुणः त्वदन्यः को वा मे त्रिजगति शरण्यः पशुपते स्वाहा। ॐ प्रभुस्त्वं दीनानां खलु परमबन्धुः पशुपते प्रमुख्योऽहं तेषाम् अपि किमुत बन्धुत्वमनयोः त्वयैव क्षन्तव्याः शिवमदपराधाश्च सकलाः प्रयत्नात् कर्तव्यम् मदवनमियं बन्धुसरणि स्वाहा। ॐ उपेक्षा नो चेत् किं न हरसि भवध्यानविमुखाम् दुराशा भूयिष्ठान् विधिलिपिमशक्तो यदि भवान् शिरस्तद्वैधात्रम् न खलु सुवृत्तम् पशुपते कथं वा निर्यत्नम् करणमुखेनैव लुलितम् स्वाहा। ॐ विरिञ्चिर्दीर्घायुः भवतु भवता तत्परशिरः चतुष्कम् संरक्ष्यम् सकलभुवि दैन्यम् लिखितवान् विचारः को वा विशद कृपया पाति शिवते कटाक्षव्यापारः स्वयमपि च दीनावनपरः स्वाहा। ॐ पलाद्वा पुण्यानां मयि करुणया वा त्वयि विभो प्रसन्ने मे स्वामिन् भवदमलपादाब्जयुगलम् कथं पश्येयं वा स्थगयति नमः सम्भ्रमजुषा लिलिम्बानां श्रेणिः निजकनकमाणिक्यमकुटैः स्वाहा। ॐ त्वमेको लोकानां परमफलदो दिव्यपदवीं वहन्तस्त्वन्मूलाम् पुनरपि भजन्ते हरिमुखाः कियद्वा दाक्षिण्यम् तव शिवमुदाशा च कियति कदा वामद्रक्षा वहसि करुणापूरिणदृशा स्वाहा। ॐ दुराशा भूयिष्ठे दुरदिवगृहद्वारघटके दुरन्ते संसारे दुरितनिलये दुःखजनके मदायासं किं न व्यपनयसि कस्योपकृतये वदेयं प्रीतिश्चेत् तव शिवकृतार्था खलु वयं स्वाहा। ॐ सदा मोहाटव्या चलति युवतीनां कुचगिरौ नटत्याशा शाखा स्वटति झटिति स्वैरमभितः कपालीं भिक्षो मे हृदय कपिमत्यन्त चपलम् दृढं भक्त्या बद्ध्वा शिव भवदधीनं कुरु विभो स्वाहा। ॐ धृतिस्तं बाधारां दृढगुणनिबद्धां सगमनां विचित्रां पद्माढ्यां प्रतिदिवस सन्मार्गघटिताम् स्मरारे मच्छेदः स्फुटपटकुटीम् प्राप्य विशदाम् जयस्वाभिं शक्त्या सह शिवगणैः सेवित विभो स्वाहा। ॐ प्रलोभाद्यैरर्था हरणपरतन्तोऽधनिगृहे प्रवेशोद्युक्तः सन् भ्रमति बहुधा तस्करपते इमम् चेतश्चोरम् कथमिह सखे शङ्कर विभो तवाधीनम् कृत्वा मयि निरपराधे कुरु कृपाम् स्वाहा। ॐ करोमि त्वत्पूजाम् सपदि सुखदो मे भव विभो विधित्वम् विष्णुत्वम् दिशसि खलु तस्याः फलमिति पुनश्च त्वाम् द्रष्टुम् दिवि वहन् पक्षिमृगदा अदृष्टा तत्खेदम् कथमिह सहे शङ्कर विभो स्वाहा। ॐ कदा वा कैलासे कनकमणिसौधे सह गणैः वसन् शम्भोरग्रे स्फुटघटितमूर्धाञ्जलिपुटः विभो साम्ब स्वामिन् परमशिव पाहीति निगदन् विधातॄणाम् कल्पान् क्षणमिव विनेष्यामि सुखदः स्वाहा। ॐ स्तवैर्ब्रह्मादीनाम् जय जय वचोभिर्नियमिनाम् गणानाम् केलीभिः मदकलमहोक्षस्य ककुदे स्थिरम् नीलग्रीवम् त्रिनयनमुमाश्लिष्टवपुषम् कदा त्वाम् पश्येयम् कदधृतमृगम् खण्डपरशुम् स्वाहा। ॐ कदा वा त्वाम् दृष्ट्वा गिरिशभव्याङ्घ्रियुगलम् गृहीत्वा हस्ताभ्याम् शिरसि नयने वक्षसि वहन् समाश्लिष्याघ्राय स्फुटजलजगन्धान् परिमलान् नलाभ्याम् ब्रह्माद्यैः मुदमनुभविष्यामि हृदये स्वाहा। ॐ करस्थे हेमाद्रौ गिरिशनिकटस्थे धनपतौ गृहस्थे स्वर्भुजा मरसुरभिचिन्ताभिनिगणे शिरस्थे शीतांशो चरणयुगलस्थे किल शुभे कमर्थं दास्येऽहं भवतु भवदर्थं मम मनः स्वाहा। सारूप्यं शिव तव पूजने शिव महादेवेति सङ्कीर्तने सामीप्यं शिव भक्तिधुर्यजनता साङ्गत्य सम्भाषणे सालोक्यं च चराचरात्मकतनु ध्याने भवानीपते सायुज्यं मम सिद्धमत्र भवति स्वामिन् कृतार्थोऽस्म्यहं स्वाहा। त्वत्पादाम्बुजमर्चयामि परमं त्वां चिन्तयाम्यन्महं त्वामीशं शरणं व्रजामि वचसा त्वामेव याचे विभो। वीक्षां मे दिश चाक्षुषीं सकरुणां दिव्यैश्चिरं प्रार्थितां शम्भो लोकगुरो मदीय मनसः सौख्योपदेशं कुरु स्वाहा। वस्त्रोद्धूतविधौ सहस्रकरदान् पुष्पार्चने विष्णुना गन्धे गन्धवहात्मतान्नपचने बर्हिर्मुखाध्यक्षता पात्रे काञ्चन गर्भदास्ति मयि चेत् भालेन्दुचूडामणे शुश्रूषां करवाणि ते पशुपते स्वामिं त्रिलोकी गुरो स्वाहा। कलामरातिभयदः क्ष्वेरं कथं वा त्वया दृष्टः किं च करे धृतः करतले किं पक्वजम्भोफलम् जिह्वायां निहितश्च सिद्धगुटिका वा कण्ठदेशे प्रदः किं ते नीलमनिर्विभूषणमयम् शम्भो महात्मन् वद स्वाहा। ॐ नालं वा सकृदेव देव भवतः सेवानतिर्वानुतिः। पूजा वा स्मरणम् कदा श्रवणमपि आलोकनम् मादृशाम् स्वामिन्नस्थिरदेवतानुसरणा यासेन किम् लभ्यते। का वा मुक्तिरितः कुतो भवति चेत् किम् प्रार्थनीयम् तदा स्वाहा। ॐ किम् ब्रूमस्तव साहसम् पशुपते कस्यास्ति शम्भो भवत् धैर्यम् चेदृशमात्मनस्थितिर्यम् चान्ये कथम् लभ्यते। पश्यद्देवगणम् प्रसन्मुनिगणम् नश्यत् प्रपञ्चम् लयम् पश्यन् निर्भय एक एव विहरति आनन्दसान्द्रो भवान् स्वाहा। ॐ योगक्षेम दुरन्धरस्य सकलः श्रेयः प्रदोद्योगिनो दृष्टादृष्टमतोपदेशकृतिनो बाह्यान्तरव्यापिनः सर्वज्ञस्य दयाकरस्य भवतः किं देवितव्यं मया शम्भो त्वं परमान्तरङ्ग इति मे चित्ते स्मराम्यन्महं स्वाहा। कालभैरवं भजे। भानुकोटिभास्वरं भवाब्धितारकं परं नीलकण्ठमीप्सितार्थदायकं त्रिलोचनं कालकालमम्भुजाक्षमस्तशूलमक्षरं काशिकापुरादिनाथ कालभैरवं भजे। काशिकापुरादिनाथ कालभैरवं भजे। शूलटङ्कपाशदण्डपाणिमादिकारणं श्यामकायमादिदेवमक्षरं निरामयं भीमविक्रमं प्रभुं विचित्रपाण्डवप्रियं काशिकापुराधिनाथ कालभैरवं भजे। काशिकापुराधिनाथ कालभैरवं भजे। भुक्तिमुक्तिदायकं प्रशस्तचारुविग्रहं भक्तवत्सलं स्थिरं समस्तलोकविग्रहं निक्वणं मनोज्ञ हेम किङ्किणीलसत्कटिं काशिकापुराधिनाथ कालभैरवं भजे। काशिकापुराधिनाथ कालभैरवं भजे। धर्मसेतुपालकं त्वधर्ममार्गनाशकं कर्मपाशमोचकं सुशर्मदायकं विभुं स्वर्णवर्णकेशपाशशोभिताङ्ग निर्मलं काशिकापुराधिनाथ कालभैरवं भजे। काशिकापुराधिनाथ कालभैरवं भजे। ॐ स्वस्ति। विष्णवे नमः। विष्णवे नमः। विष्णवे नमः। ॐ सन्ध्यारम्भ विजृम्भितं श्रुतिशिरस्थानान्तराधिष्ठितं सप्रेम भ्रमराभिराम श्वासानशोषं भोगेन्द्राभरणं समस्तसुवनः पूज्यं गुणाविष्कृतं सेवे श्रीमल्लिकार्जुन महालिङ्गं शिवालिङ्गितं स्वाहा। ॐ भृङ्गीच्चानतनोत्करकरिमदग्राही स्फुरन् माधव ह्लादो नादयुतो महासिदवपुः पञ्चेषुणा चादृतः सत्पक्षः सुमनो वनेषु स पुनः साक्षान्मदीये मनो राजीवे भ्रमराधिपो विहरतां श्रीशैलवासी विभुः स्वाहा। ॐ कारुण्यामृतवर्षिणं घनविपद्ग्रीष्मच्चिदा कर्मठम् विद्यासस्य फलोदयाय सुमनः संसेव्यमिच्छाकृतिम् नृत्यद्भक्तमयूरमद्विनिलयं चञ्चज्जडामण्डलम् शम्भो वाञ्छति नीलकन्धर सदा त्वां मे मनश्चातकः स्वाहा। ॐ आकाशेन शिखी समस्तफणिना नेत्राकलापीनता नुग्राहि प्रणवोपदेश निनदै केकेति योगीयते। श्यामां शैलसमुद्भव गतरुचिं दृष्ट्वा नटन्तं मुदा वेदान्तोपवने विहार रसिकन्तं नीलकण्ठं भजे स्वाहा। ॐ सन्ध्याघर्मदिनात्ययो हरिकर घाता प्रभूतानक भानो वारिदगर्जितं दिविशदां दृष्टिच्छटा चञ्चला भक्तानां परितोष भाष्पवितर्वृष्टिर्मयूरी शिवा यस्मिन्नुज्ज्वलताण्डवं विजयते तं नीलकण्ठं भजे स्वाहा। ॐ आद्यायामित तेजसे श्रुतिपदैर्वेद्याय साध्यायते विद्यानन्दमयात्मने तु जगतः संरक्षणोद्योगिने ध्येयायाखिल योगिभिः सुरगणैर्ज्ञेयाय मायाविने सम्यक्ताण्डव सम्भ्रमाय जटिने सेयन्नतिः शम्भवे स्वाहा। ॐ नित्याय त्रिगुणात्मने पुरजिते कात्यायने श्रेयसे सत्यायादिकुटुम्बिने मुनिमनः प्रत्यक्षचिन्मूर्तये माया सृष्ट जगत्त्रयाय सकलाम्नायान्त सञ्चारिणे सायं ताण्डव सम्भ्रमाय जटिने सेयन्नतिः शम्भवे स्वाहा। ॐ नित्यस्वोदरपूरणाय सकलान्नुद्दिश्य वित्ताशया व्यर्थं पर्यटनं करोमि भवतः सेवान्न जाने विभो मज्जन्मानरपुण्यपाकबलदस्त्वं शर्व सर्वान्तरः तिष्ठस्येव हितेन वा पशुपते ते रक्षणीयोऽस्म्यहं स्वाहा। ॐ एको वारि च बान्धवः क्षितिनभो व्याप्तं तमो मण्डलम् भित्त्वालोचनगोचरोऽपि भवति त्वं कोटिसूर्यप्रभः वेद्यः किं न भवस्य हो घनतरं कीदृग्भवेन्मत्तमः तत्सर्वं व्यपनीय मे पशुपते साक्षात् प्रसन्नो भव स्वाहा। ॐ हंसः पद्मवनं समिच्छति यथा नीलाम्बुदं चातकः कोकः कोकनदप्रियं प्रतिदिनं चन्द्रं चकोरस्तथा चेतो वाञ्छति मामकं पशुपते चिन्मार्गमज्ञं विभो गौरीनाथ भवत्पदाब्जयुगलं कैवल्यसौख्यप्रदं स्वाहा। ॐ रोधस्थो जहृतश्रमेण पथिकाश्छायां तरोर्वृष्टितो भीतस्वस्थगृहं गृहस्थमतिथिर्धीनः प्रभुं धार्मिकम् दीपं सन्तमसाकुलश्च शिखिनं शीताव्रतस्थं तथा चेतः सर्वभयापहं व्रजसुखं शम्भो पदारोरुहं स्वाहा। ॐ अङ्कोलं निजबीजसन्ततिरजस्कान्तोपलं सूचिका साध्वी नैज विभुं लताक्षितिरुहं सिन्धुः सरद्वन्द्वम् प्राप्नोति यथा तथा पशुपते पादारविन्दद्वयम् चेतो वृत्तिरुपेत्य सदा सा भक्तिरित्युच्यते स्वाहा। ॐ आनन्दाश्रुविरातनोति पुलकं नैर्मल्यतश्छादनम् वाचाशङ्खमुखे श्रुतैश्च जठरापूर्तिं चरित्रामृतैः रुद्राक्षैर्भसितेन देव वपुषो रक्षां भवद्भावना पर्यङ्के विनिवेश्य भक्तिजनने भक्तार्भकं रक्षति स्वाहा। ॐ मार्गावर्तितपादुका पशुपते रङ्गस्य कूर्चायते गण्डूषाम्बुनिषेचनं पुनरिपोर्दिव्याभिषेकायते किञ्चिद्भक्षितमांसशेषकबलं नव्योपहारायते भक्तिः किन्न करोत्यहो वनचरो भक्तावतं सायते स्वाहा। ॐ वक्षस्ताडनमन्तकस्य कठिनापस्मारसम्मर्दनम् भूभृत्पर्यटनम् नमत्सुरशिरः कोटीरसङ्घर्षणम् कर्मेदम् मृदुलस्य तावकपदद्वन्द्वस्य किम् वोचितम् मच्चेतो मणिपादुका विहरणम् शम्भो सदाङ्गीकुरु स्वाहा। परितोषवर्षम् सम्पूरितो भवति यस्य मनस्तनातन। ॐ नित्यं योगिमनः सरोजदलसञ्चारक्षः सम्भोतेरगतं ततोरयवराक्षिः अत्यन्तं मृदुलं तदङ्घ्रियुगलं मनोऽस्य कठिनं शिरसा चैव सदा शिवं नमामि स्वाहा। ॐ आद्या विद्या हृद्गता निर्गतासि विद्या हृद्या दुर्गता तत्प्रसादात् सेवे नित्यं श्रीकरं त्वत्पदाब्जं भावे मुक्तिर्भाजनं राजमौले स्वाहा। ॐ दूरीकृतानि दुरितानि दुरक्षराणि दौर्भाग्य दुःख दुरहङ्कृतानि दुर्वचांसि सारं त्वदीय चरितं नितरां पिबन्तं गौरीशमामिह समुद्धर सत्कटाक्षैः स्वाहा। ॐ सोमकलाधरमौलौ कोमलघनकन्धरे महामहसि।